व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरिचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेपि विद्वांसः सर्वे सहृदयाः जिज्ञासवः छात्राः सर्वेपि उपस्थिताः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य यः विषयः यस्तने मध्ये त्रुटितः तस्मादेव स्थानात् पुनः प्रारभ्यते येन समेषां बोधः सम्यक् स्यात्। तत्र स्थानी प्रकल्पयेदेतावनुस्वारो यथा यणम् इति श्लोकवार्तिकं वर्तते। एतस्य व्याख्यानं यद्यपि ह्यस्तने अभवत् किन्तु मध्ये त्रुटितः यन्त्रदोषकारणात् अतः अस्मादेव स्थानात् आरभ्यते। प्रथमं समाधानं तु जातं यस्य चर्चा पूर्वं विहिता आसीत्। अधुना अत्र एतस्मिन् व्याख्याने वार्तिककारः कथयति यस्य सत्ता नास्ति तथापि परिकल्पना भवितुमर्हति इति कश्चन नियमः। यथा अतएव तत्र प्रतिपादयति संवृतस्थानी संवृतौ दीर्घप्लुतौ प्रकल्पयेत अनुस्वारो यथा यणम् तद्यथा संयन्ता संवत्सरः यल्लोकं तल्लोकम् अनुस्वारः स्थानी प्रकल्पय अनुस्वारः स्थानी यणम् अनुनासिकं प्रकल्पयति इति विचारः वर्तते। अत्र किमस्ति संपूर्वक यमधातोः त्रिच् प्रत्यये कृते सति प्रथमैकवचने संयन्ता इति रूपं भवति। सम इत्यस्य वत्सर इत्यनेन समासे सति संवत्सरः इति रूपं भवति। यम लोकं तम लोकम् इति वाक्यं वर्तते द्वितीयान्तं वाक्यम्। अत्र सम इत्यत्र म यः वर्तते एवं संवत्सरः इत्यत्र समधन वत्सरः इत्यत्र यः मकारः एवं यम इत्यत्र यः मकारः तम इत्यत्र यः मकारः सर्वत्र मोनुस्वार इति सूत्रेण अनुस्वारः भवति। अनुस्वारस्य यै परसवर्णः इति सूत्रेण अत्र सर्वत्र परसवर्णः भवति। परसवर्णेन अनुस्वारस्य स्थाने यकारे परे परसवर्णः अत्र तत्र अनुनासिक यकारः भवति तेन संयन्ता इति विजायते। एवं समधन वत्सर इत्यत्र मकारस्य अनुस्वारे सति अनुस्वारस्य स्थाने परस्य वकारस्य सवर्णः अनुनासिकः वकारः जायते तेन संवत्सरः भवति। एवं यल्लोकं तल्लोकम् इत्यत्रापि लकारे परे तत्र यः अनुस्वारः तस्य स्थाने अनुनासिकः लकारः भवति तेन यल्लोकं तल्लोकम् इति जायते। अत्र यद्यपि स्वतन्त्रतया तत्र प्रश्नकर्तुः दृष्ट्या अनुनासिकः यकारः वकारः लकारः नास्ति किन्तु अनुस्वारस्य स्थानित्वेन तस्य एतेषां अनुस्वार या स्थानीयः अनुस्वारः वर्तते तस्य आदेशत्वेन परस्य यावला इति समुदायस्य यः तत्र अनुनासिकः यावला तस्य परिकल्पना क्रियते तेन संयन्ता संवत्सरः यल्लोकं तल्लोकम् इति सिद्ध्यति। एवमेव यः स्थानी वर्तते
ह्रस्वः आकारः यः तत्र संवृतः वर्तते तस्य स्थाने यदा दीर्घः भवति अकासवर्णे दीर्घ इति सूत्रेण नहीं सुपिच इति सूत्रेण वृक्षाभ्याम इत्यत्र सुपिच इति सूत्रेण यदा दीर्घः भवति एवं देवदत्त इत्यत्र प्लुत विधानं भवति तत्र दूराद्धूते च इति सूत्रेण तो आन्तरतम्यात् अत्रापि ह्रस्वस्य संवृतस्य स्थाने सुपिच इति सूत्रेण यस्य दीर्घस्य विधानं भविष्यति सह दीर्घः तत्र संवृतः एव स्यात् संवृतः आकारः एवं अत्रापि देवदत्त इत्यत्र त घटकः आकारः यः ह्रस्वः संवृतः वर्तते तस्य स्थाने प्लुतो संवृतः आकारः प्लुतः स्यात् इति तात्पर्यं वर्तते स्थाने प्रकल्पयेत् अनुस्वारो यथा एणम् इत्यस्य तात्पर्यं वर्तते। तो इत्थं कश्चन विचारः भाष्यकारेण कस्यचित् यः विचारः वर्तते भाष्यकारः सुखी यः विचारः नास्ति स उपस्थापितः भाष्यकारः तस्य समाधानं वदति विषमः उपन्यासः युक्तं यत् सतः तत्र प्रकृतिर्भवति सन्ति हि यणः सानुनासिका निरुनासिकाश्च दीर्घप्लुतौ पुनर्नैव लोके न च वेदे संवृतौ स्तः कौ तर्हि विवृतौ यौ स्तः तौ भविष्यतः। तात्पर्यम् इत्थं वर्तते युक्तं यत् सतः तत्र प्रकृतिर्भवति अयं नियमः यस्य सत्ता लोके भवति तस्यैव परिकल्पना अपि भवति यतो हि अनुनासिक यावालानां सत्ता वर्तते तत्रैव लिखितं वर्तते अनुनासिका ननुनासिक भेदन यवला द्विधाः इति लिखितं वर्तते सिद्धान्तकौमुद्यामपि लघुसिद्धान्तकौमुद्यामपि भाष्येऽपि वर्तते। एवमेव अत्रापि यतो हि यावला अनुनासिकाः वर्तन्ते अतः अनुस्वारस्य स्थाने परस्य यकारस्य सवर्णः परस्य वकारस्य सवर्णः परस्य लकारस्य सवर्णः अनुनासिकः यकारः वकारः लकारः क्रमशः विधीयन्ते तत्तु भवति किन्तु यादृशम् उदाहरणं तद्रीत्या यद् उदाहर्यं वर्तते तद् भिन्नं वर्तते यतो हि तत्र संवृतः दीर्घः आकारः संवृतः प्लुतः आकारः अस्त्येव नहीं तस्य सत्यैव नास्ति अतः तस्य परिकल्पनं कथमपि न कर्तुं शक्यते। अतएव लिखितं तत्र दीर्घप्लुतौ पूर्णैव लोके न च वेदे संवृतौ स्तः कौ तर्हि विवृतौ यौ स्तः तौ भविष्यतः अर्थात विवृतौ एव वर्तेते दीर्घप्लुतौ अतः विवृतयोः एव दीर्घप्लुतयोः विधानं भविष्यति संवृतौ दीर्घप्लुतौ नास्तः अतः तयोर्विधानमपि न भविष्यति। तात्पर्यं किमस्ति कस्यचिदपि परिकल्पना तदैव भवति यस्य कुत्रापि प्रसिद्धिर्वर्तते। यदा एकः श्लोकः वर्तते एष बन्ध्या सुतो याति खपुष्पकृत शेखरः कुर्मक्षीरचयस्नातः शशशृंग धनुर्धरः। अत्र यद्यपि बन्ध्या सुतस्य प्रसिद्धिर्नास्ति खपुष्पस्यापि तत्र प्रसिद्धिर्नास्ति कुर्मक्षीरस्यापि प्रसिद्धिर्नास्ति एवमेव शशशृंगस्यापि प्रसिद्धिर्नास्ति यतो एतेषां तत्र लोके सत्तैव न वर्तते किन्तु पृथक पृथक सत्ता वर्तते समेषां यथा बन्ध्यायाः पृथक सत्ता वर्तते क्वचित् सुतस्यापि सत्ता वर्तते आकाशस्यापि सत्ता वर्तते कुत्रापि पुष्पस्यापि सत्ता वर्तते एवमेव कूर्मस्यापि सत्ता वर्तते कुत्रचित् क्षीरस्यापि सत्ता वर्तते शशस्यापि सत्ता वर्तते क्वचित् शृंगस्यापि सत्ता वर्तते। तर्हि अत्र तेषां बुद्धौ परिकल्पना कर्तुं शक्यते
कदाचित बंध्या सूतस्य परिकल्पना स्यात्, कदाचित शस्त्रशृंगस्य परिकल्पना स्यात्, खपुष्पस्य परिकल्पना स्यात्, कुर्मक्षीरस्य परिकल्पना स्यात्। किंतु तेषां सम्मिलिता या सत्ता सा नास्ति। बुद्धौ भवतु नाम तस्य स्वरूपस्य अवस्थानं कर्तुं शक्नुयात्, किंतु बाह्य सत्तायाः अप्रसिद्धत्वात् तस्य परिकल्पना कथंचित् न कर्तुं शक्यते। अतएव एते शब्दाः असत् शब्दाः कथ्यन्ते बाह्यार्थस्य अप्रसिद्धत्वात्। एवमेव एतेषामपि कदाचित् परिकल्पना कर्तुं शक्यते दीर्घप्लुतयोः संवृतयोः, किंतु एतेषां यतो हि संवृतस्यापि सत्ता वर्तते ह्रस्व्याकारे, दीर्घप्लुतस्यापि क्वचित् पृथक् पृथक् सत्ता वर्तते, किंतु दीर्घप्लुतयोः संवृतयोः सत्ता क्वचित् नास्ति। अतः तस्य परिकल्पनमपि कथंचित् न कर्तुं शक्यते इति भाष्यकारस्य तात्पर्यं वर्तते। यतो हि ह्रस्वः अकारः संवृतः प्रसिद्धः वर्तते, विवृतौ एव दीर्घप्लुतौ प्रसिद्धौ वर्तेते। अतः अत्र आन्तरतम्यादपि तत्र दीर्घस्य स्थाने तत्र दीर्घस्य यद्विधानं सुप्यते सूत्रवृक्षाभ्यां यत्र भविष्यति, देवदत्तो इत्यत्र दूराद्धूते इति सूत्रे यत् प्लुतस्य विधानं भविष्यति, तद्विधानं तत्र संवृतस्यैव दीर्घस्य प्लुतस्य च विधानं भविष्यति, अन्येषां न भविष्यति, अर्थात् संवृतस्य विधानं भवति इति तावत् विचारः सञ्जातः। अधुना पुनः प्रश्नः भवति, एवमपि कुत एतत् तुल्यस्थानौ प्रयत्नभिन्नौ भविष्यतः? न पुनः तुल्यप्रयत्नौ स्थानभिन्नौ स्याताम् ईकार उकारो वेति। अर्थात भवान् कथयति यत् सुपिच इति सूत्रेण तत्र संवृतस्य अकारस्य स्थाने वृक्षभ्याम् इत्यत्र विवृतस्य दीर्घस्य आकारस्य विधानं भविष्यति। एवमेव देवदत्त इत्यत्र तकार घटकस्य ह्रस्वस्य संवृतस्य स्थाने विवृतस्य प्लुतस्य विधानं दूराद्धूते च इति सूत्रेण भविष्यति। तया रीत्या यद्यपि अकु विसर्जनीयानां कंठ इति रीत्या सर्वेषाम् अकाराणां कंठस्थानं वर्तते, अतः कंठस्थानस्य ह्रस्वस्य अकारस्य स्थाने कंठस्थानिकः दीर्घ अकारः प्लुतः अकारः वा यत्तत्र तत्र भविष्यतः। तेन स्थान तुल्यस्थानौ वर्तेते, किन्तु प्रयत्न भिन्नौ वर्तेते। यतो ह्रस्वस्य अकारस्य यः प्रयत्नः सः संवृतः, दीर्घस्य प्लुतस्य च तत्र विवृतः प्रयत्नः, तो एवमेव तत् तुल्यस्थानौ प्रयत्न भिन्नौ भविष्यतः। न पुनः तुल्य प्रयत्नौ स्थान भिन्नौ स्याताम्। अर्थात यस्य प्रयत्नस्तु तुल्यौ वर्तेते किन्तु स्थान भिन्नौ वर्तेते, तर्हि तस्य विधानं कथं भवति इति प्रश्नः भवति। यद्यपि क्वचित् अन्येषामपि संवृत प्रयत्नः प्रसिद्धः। क्व प्रसिद्धः? तत्र सामवेदे तत्र लिखितमस्ति वृतः संवृतः अन्यत्रारभव साम्नः। एतस्मिन् वाक्ये वृतः संवृतः अन्यत्रारभव साम्नः इत्यत्र दीर्घः ईकारः दीर्घः उकारः ऋकारः एते संवृताः कथिताः सन्ति। यदा संवृताः कथिताः सन्ति तो संवृतत्वेन एतेषां तत्र विधानं क्वचित् स्यात्। भवान् कथयति दीर्घः आकारः दीर्घप्लुतः आकारः कदाचिदपि तत्र प्रसिद्धः नास्ति कुत्रापि, न लोके न च वेदे तत्र संवृतौ स्तः इति भवान् वदति। अत्र तु वेदे आगतम् इति कथं तत्र भवतः कथनम् अलीकं प्रतिभाति इति कस्यचित् प्रश्नः भवति। अयं प्रश्नः अयं विचारः प्रदीपटीकायामपि उक्तः वर्तते। अत्रोच्यते
वस्तुतः वेदेषु क्वचित् तत्र केवलं तस्मिन् वेदे तस्यां शाखायामेव तथा परंपरया कदाचित् तथा विधानं वर्तते। तो विशिष्ट विधानस्य सर्वत्र ग्रहणं न भवति। यथा तत्रैव एकारः ओकारः सर्वत्र द्विमात्रिकः एव प्रसिद्धः वर्तते, किंतु सात्यमुग्रिराणानीय शाखायां सुजाते ए श्व सुनृते अध्वर्यो ओ अद्रिभिः सुतम इत्यादौ एकमात्रिकः एकारः ओकारः पठितः वर्तते। तो अनेन न स्वीक्रियते यत्र सर्वत्रापि एकमात्रिकः एकारः ओकारो वाहक तत्र प्रयोक्तुं शक्यते। अतः भाष्यकारः तत्र लिखितवान् पार्षदकृतिरेषा तत्र भवतः, अर्थात केवलम एकस्यां शाखायां सात्यमुग्रायणीय शाखायां तथा भवतूनां प्रसिद्धं वर्तते, किंतु अन्यत्र प्रसिद्धं नास्ति। अतः सार्वत्रिकी या प्रसिद्धि सैव ग्राह्या भवति। क्वचित् एकत्रस्य प्रसिद्धस्य ग्रहणं केवलं तत्रैव क्रियते, अन्यत्र न कर्तुं शक्यते विशेषज्ञापनात् इति तात्पर्यः। अतः तत्र यस्य तुल्यस्थानः भवति प्रयत्न भिन्नः भवति तस्य कदाचित् तत्र तुल्यस्थानम् आदाय तथा प्रवृत्तिं भवितुमर्हति। वृक्षाभ्यां देवदत्त इत्यत्र वृक्षाभ्यां सुविचयते दीर्घः तर्हि तुल्यस्थानम् आदाय प्रवर्तते। एवं तुल्यस्थानमादाय एव तत्र देवदत्त इत्यत्र दूरात् धूते च इति नेन दीर्घः प्रवर्तते, प्लुतः प्रवर्तते। अतः अत्र कश्चित् दोषः न भवति, किंतु भगवतः भाष्यकारस्य अयं प्रश्नः न पुनः तुल्यस्थान भिन्नौ स्याताम् ईकारः ऊकारः इत्यस्य किं तात्पर्यम्। अर्थात ईकारस्य स्थाने ऊकारः उकारस्य स्थाने ईकारः तत्र प्रयत्न साम्यात् भवितव्यं, यतो हि सर्वेषां प्रयत्नः विवृतः भवति, विवृतं स्वराणाम् इति तत्र व्याख्यानात् अत्र उच्यते। भगवान् भाष्यकारः कथयति वक्ष्यति स्थानेन्तरतमः इत्यत्र स्थाने इति वर्तमाने पुनः स्थान ग्रहणस्य प्रयोजनं यत्रानेकविधमान्तरेण तत्र स्थानत एव आन्तर्यं बलीयो भवति इत्येषा परिभाषा तत्र निष्पद्यते। यतो स्थानेन्तरतमः इति सूत्रात् पूर्वं तत्र षष्ठीय स्थाने योग इति सूत्रं वर्तते। तो तस्मादेव स्थाने इत्यस्य अत्र अनुवृत्तिर्भविष्यति। पुनः स्थानेन्तरतमः इति सूत्रे स्थाने ग्रहणं किमर्थम् इति प्रश्नः वर्तते। तत्र स्थाने ग्रहणं व्यर्थीभूय तत्र प्रकल्पयति, परिकल्पनां करोति, ज्ञापयति यत्रानेकविधमान्तर्यं तत्र स्थानता आन्तर्यं बलीयः। अत्र षष्ठीय स्थाने योग इति सूत्रे अत्र एक यद्यपि तत्र स्थाने योगा इति तत्र वर्तते, समस्तं पदं वर्तते। तो समस्त पदस्य तत्र सत्वात् एक योग निर्दिष्टानां सही प्रवृत्ति सही निवृत्ति इति रीत्या स्थाने योगा इत्यस्य संपूर्णस्य वाक्यस्य अत्र अनुवृत्तिर्भवेत्। तथापि तत्र क्वचित् एक देशोप्यनुवर्तते इत्यपि एषा परिभाषा वर्तते। तया परिभाषया स्वरितत्व प्रतिज्ञाबलात् एक देशस्यापि अनुवृत्तिर्भवत्येव क्वचित् इष्टस्थले। अतः स्थानेन्तरतम इति सूत्रे स्थाने योगा षष्ठीय स्थाने योगा इति सूत्रात् स्थानित्यस्यापि अनुवृत्तिर्भवितुमर्हति। तदा अत्र स्थाने ग्रहणस्य आवश्यकता नास्ति इति कश्चन प्रश्नः भवति। तत्र स्थाने ग्रहणं व्यर्थीभूय इमां परिभाषां परिकल्पयति यत् यत्र अनेकविधमान्तर्यं तत्र स्थानता आन्तर्यं बलीयः। अत्र स्थाने यद् ग्रहणं वर्तते तो अत्र इयं परिभाषा या वर्तते यत्र यस्मिन् स्थले अनेकविधम् आन्तर्यम्, अनेकविधं नाम तत्र अनेक रूपेण उपस्थितं यद् आन्तर्यं सादृश्यं
तत्र स्थानत एव आंतर्यम बलीयो भवति। तत्र स्थानत अर्थात स्थानेन, स्थानतः अत्र यह पंचमी विभक्ति तत्र पंचम्या तत्र तसिल प्रत्ययः नास्ति, अपि सर्वविभक्तिभ्यः तसिः अत्र मत्वा अत्र करणे अर्थे अत्र तसि प्रत्ययः वर्तते। तो स्थानेन एव आंतर्यम बलीयः इति तस्य नियमः भवति। तेन यत्र अनेकविधम्, अनेकविधम् अर्थात् शब्दस्य शब्देन सह किं किम् आंतर्यं भवितुमर्हति। तो यतो स्थान साम्यं भवति, अतः स्थानकृत आंतर्यं भवितुमर्हति। अपि च तत्र तेषां बाह्य प्रयत्नोऽपि गृह्यते, बाह्य प्रयत्नः अपि वर्तते। अन्येपि तत्र केचन तत्र धर्माः भवितुमर्हन्ति, तान् सर्वान् धर्मान् आदाय अत्र गुणकृत सादृश्यम् अपि गृह्यते। एवमेव अर्थकृत सादृश्यं गृह्यते, प्रमाणकृत सादृश्यं गृह्यते। तो सामान्येन तत्र चतुर्विधं सादृश्यम् अत्र भवति। स्थानकृतं सादृश्यं, गुणकृतं सादृश्यं, अर्थकृतं सादृश्यं, प्रमाणकृतं सादृश्यम्। अत्र सर्वेषु प्राप्तेषु अत्र स्थानकृतं सादृश्यम् अधिकं बलवत् भवति इति कृत्वा अत्र तादृशं स्वरूपं ज्ञायते। अत्र प्रत्येकं तत्र स्वरूपं भिन्नं भिन्नं वर्तते। यथा अत्र स्थानकृत सादृश्यस्य विषयः यः वर्तते तत्सादृश्यं तत्र गृह्यते अत्र इको यण् इत्यादि सूत्रे विषये। तत्र इका स्थाने यण् भवति, तत्सादृश्यमाद स्थान सादृश्यमादाय प्रवर्तते। एवमेव तत्र स्थान गुणकृत इत्यस्य वाग्घरिः इति यत् उदाहरणं वर्तते, जयोहोन्यतरस्याम् इति सूत्रं, तस्य उदाहरणं ज्ञायते। एवमेव त्रिज्वत् क्रोष्टुः इत्यत्र अर्थकृत सादृश्यम् अत्र गृह्यते। एवमेव प्रमाणकृत सादृश्यम् अससुर अदसो सहस्र धातु दोमः इति सूत्रेण गृह्यते। यत्र एकमात्रिकस्य स्थाने एकमात्रिकः उकारः, द्विमात्रिकस्य स्थाने द्विमात्रिकः उकारः, त्रिमात्रिकस्य स्थाने द्विमात्रिक एकमात्रिकः द्विमात्रिकः त्रिमात्रिकः तु न गृह्यते सर्वत्र। एवं रीत्या तत्र तादृशं स्वरूपम् आगच्छति। तो अत्र भवतु नाम अत्र प्रयत्न भेदः यत्र भवति तस्य ग्रहणं तु न कर्तुं शक्यते, तस्य ग्रहणं तु कर्तुं शक्यते किन्तु स्थानभिन्नस्य ग्रहणं न कर्तुं शक्यते। अतः तुल्यस्थानौ प्रयत्नभिन्नौ भविष्यतः, तुल्यप्रयत्नौ स्थानभिन्नौ न भविष्यतः इति एतस्य प्रश्नस्य तत्र समाधानं भगवता भाष्यकारेण अत्र विहितम्। अत्र पुनः अपि एकः प्रश्नः अत्र विचारितः भवति। तत्रानुवृत्ति निर्देशे सवर्णाग्रहणम् अनर्थत्वात् इति वार्तिकः अत्र उपस्थापितः विचारवेलायां। तत्र अनुवृत्ति निर्देशे सवर्णानां ग्रहणं न प्राप्नोतु अस्य चौ यस्येति च किं कारणम् अनर्थत्वात् नहि हेते अणो ये अनुवृत्तौ के तर्हि ये अक्षर समाम्नाय उपदिश्यन्ते। यद्यपि अयं विषयः प्रसंगतः अस्माभिः व्याख्यातः, तथापि यत्र सामान्येन भाष्यकारेण पुनः अयं प्रश्नः विशिष्ट विचाराय उपस्थापितः वर्तते। तो तत्र अनुवृत्ति निर्देशे सवर्णानां ग्रहणं न प्राप्नोति। यत्र अनुवृत्तेः निर्देशः वर्तते तत्र सवर्णानां ग्रहणं न भवति। यथा अस्य चौ, तो अस्य चौ इति सूत्रेण तत्र इत्वस्य विधानं भवति। यस्येति च इति सूत्रेण अकारस्य विधानं भवति। तत्र इकारस्य उकारस्य तत्र लोपः भवति, यस्येति इति संज्ञा भवति। तो किं कारणम् अत्र प्रवृत्ति न स्यात्, यतोहि अत्र अनुवृत्ति अकारस्य अनुवृत्तिर्भवति। तो अनुवृत्तिर्यदा यत्र भवति तत्र यथा अस्य चौ यस्येति च इत्यादौ, तो अत्र सवर्णानां ग्रहणं न भवति। यस्य उल्लेखः तस्य ग्रहणं भविष्यति।
अर्थात अस्य चौत्र अकारेण केवलं ह्रस्वस्य अकारस्य ग्रहणं भविष्यति, दीर्घादीनां ग्रहणं न भविष्यति। एवं यस्येति च यो इत्यनेन अश्च इश्च यस् य इति वर्तते, तो इश्च उश्च अनयोः समाहारः य यम इति, तो यस्य इति भवति। तस्य यस्य इति च तेन इकारस्य अकारस्य च इति संज्ञा भवति। तो अत्र केवलम् इकारस्य ह्रस्वस्य इकारस्य ह्रस्वस्य अकारस्य यस्य चेतेन ग्रहणं भविष्यति। अस्य चौ इति सूत्रेण केवलं ह्रस्वस्य अकारस्य ग्रहणं भविष्यति, अन्यस्य ग्रहणं न भविष्यति। किं कारणेन ग्रहणं भविष्यति? अनर्थत्वात्, यतोहि तेषाम् अणसंज्ञा नास्ति। न हि एते अणः ये अनुवृत्तौ ये सन्ति तेषां ये अण न सन्ति। के सन्ति अण? के तर्हि ये अक्षर समाम्नाये उपदिश्यन्ते। अक्षर समाम्नाये येषाम् उपदेशः वर्तते तेषां ग्रहणं तु स्यात्, किन्तु अन्येषां ग्रहणं न भवितुमर्हति ये अक्षर समाम्नाये न पठिताः सन्ति। अत्र यद्यपि अत्रापि अकारस्यापि ग्रहणम् अण्त्वेन न भविष्यत् तात्पर्यम्, यतोहि अणिति संज्ञा अयुण् घटकस्य घटकानाम् अ इ उ एतेषां वर्णानामेव भविष्यति इति तात्पर्यम्। अत्र समाधानं भवति एकत्वात् अकारस्य सिद्धम्। अकारस्तु एकः एव। यः अकारः अणित्यत्र पठितः स एव अकारः अस्य चौ इत्यत्रापि पठितः, यस्येति च इत्यत्रापि पठितः, अन्यत्रापि तथैव पठितः। तो कथं भवान् कथयति यत् यत् अक्षर समाम्नाये ये उपदिष्टाः तेषां ग्रहणं भविष्यति, येषां ग्रहणं न भविष्यति? एकत्वात् अकारस्य सिद्धम् इति किंचित समाधानं भवति। एकः अयम् अकारः यस्य अक्षर समाम्नाये यश्च अनुवृत्तौ यश्च धात्वादिस्थः इति एकः तत्र एकं समाधानं तत्र भाष्यकारेण दत्तं, तेन सर्वत्र तस्य ग्रहणं भवितुमर्हति इति तत्र अयं विचारः प्रकटितः। अत्रोच्यते भाष्यकारस्तत्र भाष्यकारः किं, यतोहि अयं प्रश्नः वार्तिककारेण उपस्थापितः, वार्तिककारेणे एव अत्र अपरोपि आक्षेपः अत्र दत्तः वर्तते। अनुबन्धसङ्करस्तु, अर्थात अनुबन्धसङ्करस्तु प्राप्नोति, अनुबन्धस्य साङ्कर्यं भविष्यति। कथं? यदा एकः एव अकारः, तत्र सः अकारः क्वचित् णित् कथितः, क्वचित् कित् कथितः। तो यत्र यः णित् वर्तते तर्हि तत्र णिदुद्देशकं यत् कार्यं तद् भवति, यत्र कित् वर्तते तत्र किदुद्देशकं यत् कार्यं तद् भवति। किन्तु अत्र किं स्यात्? अकारस्य एकत्वात् यत्र सः कित् वर्तते तत्रापि णिदुद्देशकं कार्यं स्यात्, यत्र च णित् वर्तते तत्र किदुद्देशकं कार्यं स्यात्। एवं रूपेण अनुबन्धशङ्करः भविष्यति। अनुबन्धशङ्करस्तु प्राप्नोति कर्मण्यण् आतुर्नुसर्गकः इति के पीडित कार्यं णित्कृतं प्राप्नोति। तो णित्कृतं नाम णिदुद्देशकं यत् कार्यं, यथा चोणित् इति वृद्धिः अथा तुब्धाय इति वृद्धिर्वा यत् कार्यं तत् अत्रापि भविष्यति, क प्रत्यये सत्यपि भविष्यति। एवं कित् इति कित् कार्यं णित् तत्र णित्यपि भवति। एवं अनुबन्धशङ्करस्य स्थितिः प्राप्नोति इति तत्र दोषः तत्र एक अकारस्य एकत्वे स्वीकारे। अत्रोच्यते एकाजनेकाज ग्रहणेषु चानुपपत्तिः इति प्रथमः दोषः पूर्वं दत्तः। द्वितीयः दोषः दत्तः एकाजनेकाज ग्रहणेषु चानुपपत्तिः, अर्थात यत्र एकः एव अकारः द्विधा पठितः वर्तते, त्रिधा वा पठितः वर्तते, तत्रापि एकाच्त्वं स्वीकरणीयं स्यात्, द्व्यच्त्वं न स्यात्। एकाज अनेकाज ग्रहणेषु चानुपत्तिर्भवति। तत्र को दोषः?
किरीणा गिरिणा इति एकाज लक्षणम अंतोदात्तत्वं प्राप्नोति। यथा किरीणा गिरिणा इति वर्तते, अत्र किरि शब्दः गिरि शब्दः अस्मात् तृतीया एकवचने टा इति प्राप्नोति, टा विभक्तिर्भवति, तस्य स्थाने अंगोनास्त्रियां विसूत्रेण न कृते णत्वे किरीणा गिरिणा भवति। अत्र सावेकाशस्तृतीयादिर्विभक्तिः इति सूत्रं वर्तते। तो हलादि विभक्ति यः भवति एकाच विभक्ति, तृतीयादि एक विभक्ति यः भवति, तत्र उदात्तत्वं प्राप्नुयात्। यद्यपि अनुदात्तो सुप्रीत इति सूत्रेण अत्र अनुदात्तता सिद्ध्यति, किन्तु सावेकाचस्तृतीयादि विभक्ति इति सूत्रेण अत्र उदात्तत्वं प्राप्नुयात्। कथम्? अयं किरि शब्दः गिरि शब्दः एकाच भवति, यतोहि उभयत्र केवलम् इकारः एव तिष्ठति, इकार भिन्नः कश्चन अन्यः अच नास्ति, अतः एकाचत्वम् अत्र तिष्ठति। तो एकाचत्वस्य अत्र सत्वात् किरि किरि इत्यादौ सावेकाचस्तृतीयादि विभक्ति इति सूत्रेण तस्मात् विहिता या ट विभक्तिः अत्र उदात्ता स्यात् इति एकः दोषः। अपरः दोषः भवति ये च घटेन तरति घटिकः इति द्वज लक्षण स्थन न प्राप्नोति। तो नौ द्वचष्ठन इति सूत्रं वर्तते। तो नौ शब्दात् द्वच शब्दात् स्थन प्रत्ययः भवति, घटेन तरति घटिकः इति रूपं निष्पद्यते। अत्र घट शब्दः एकाच भवति, यतो उभयत्र केवलम् अकारः एव तिष्ठति। तो अत्र एकाचत्वात् अत्र स्थन प्रत्ययः स्यादेव नहीं, तर्हि घटिका इति रूपस्य सिद्धिर् कथमपि न भवितुमर्हति। तो अयं दोषः भवति इत्यत्र तत्रोच्यते इति तत्र दोषद्वयम्। तृतीयः दोषः अपि भवति, द्रव्यवच्चोपचाराः प्राप्नुवन्ति। तद् यथा द्रव्येषु नैकेन घटेन अनेके युगपत् कार्यं करोति, एवं इमम् अकारं न अनेकः युगपत् उच्चारयेत्। तो द्रव्यवत् उपचारः अर्थात् व्यवहारः भविष्यन्ति। यथा द्रव्यस्य किं भवति? यदा भवान् कञ्चित् एकं घटं गृहीतवान्, तेन घटेन जलाहारणादिकं भवान् एकाकी एव एकस्मिन् काले कर्तुम् अर्हति, अन्यस्मिन् काले कश्चन अन्यः अपि कर्तुं शक्नुयात्, किन्तु एक युगपत् अनेकः तत्र एकेनैव घटेन कार्यं कर्तुं नार्हति। एवमेव अत्र एकम् अकारं युगपत् अनेके जनाः उच्चारयितुं न शक्ष्यन्ति, यतो हि अकारस्तु एकः एव वर्तते। एवमेव तत्र अयमपि अपरः दोषः आगच्छति। तो द्रव्यवच्चोपचाराः प्राप्नुवन्ति, तद् यथा द्रव्येषु न एकेन घटेन अनेकः युगपत् कार्यं करोति, यथा अनेकः युगपत् कार्यम् एकेन घटेन न कर्तुं शक्नोति, तथैव एकम् अकारम् अनेकः युगपत् न उच्चारयितुं शक्नोति। इत्थं ज्ञायते। भाष्यकारः समेषां समाधानं क्रमशः करोति। प्रथमः आक्षेपः आसीत् अनुबन्धशङ्करः भवति। तस्य समाधानं कथयति, विषयेण तु नानालिङ्गकरणात् सिद्धम्। यदयं विषये विषये नानालिङ्गम् अकारं करोति कर्मण्येन आतोनुसर्गे कः इति, तेन ज्ञायते न अनुबन्धशङ्करोऽस्ति। यदि हि स्यात् नानालिङ्गकरणम् अनर्थकं स्यात्, एवं एकम् एव अयं सर्वगुणम् उच्चारयेत्। तात्पर्यं किम् अस्ति? तात्पर्यम् इत्थं वर्तते, सूत्रकारः क्वचित् अकारं णित् करोति, अण् इति प्रत्ययं विधाय, अण् इति प्रत्ययरूपेण, क्वचित् कित् करोति, आतोनुसर्गिका इति सूत्रेण क प्रत्ययं विधाय। तो यद भिन्नं भिन्नं अनुबंधं विदधाति अकारे, तेन ज्ञायते यत्र यादृशम् अनुबंधकरणं वर्तते तत्रैव तस्य उपयोगिता अस्ति, अन्यत्र नास्ति। अर्थात अण् इत्यत्रैव निरुद्देशकं कार्यं भविष्यति।
आतोनुसर्गे क इत्यत्र किदुद्देशकं कार्यं भविष्यति। क प्रत्यय विषये णित कार्यं णिदुद्देशकं कार्यं, अण प्रत्यय विषये किदुद्देशकं कार्यं न भविष्यति यत् पृथक् पृथक् अनुबंधं करोति चेद इत्थं सर्वत्र तत्र तस्य तस्य अनुबंधस्य अविद्यमानेपि अन्यत्र विद्यमानत्वात् सर्वत्र भवितुमर्हेत्। तर्हि एकम एव आकारं सर्वगुण संपन्नं णित कित इत ङित इत्येवं रूपेण सर्वं कृत्वा तत्र उच्चारेत्। यस्य यादृशी आवश्यकता तेन रूपेण तत्र कार्यं स्यात्। किमर्थं पृथक् पृथक् अनुबंध करणं भगवता पाणिनिना कृतम्? अनेन ज्ञायते यत्र अनुबंध शंकरस्य यः दोषः भवतः अत्र उपस्थापितः सः दोषः नास्ति। इत्थम् एतस्य समाधानम् अत्र विहितम्। पुनः अत्र उच्यते नैतदस्ति ज्ञापकम्, एतद् ज्ञापकं नास्ति। यत् नाना यद् अयं विषये नाना लिंग अहंकारं करोति कर्मणे अतोसृगा तेन ज्ञायते नानुबंध संकरोस्ति इति कथनं भवतां वर्तते तन्न उचितं वर्तते। नैतत् अस्ति ज्ञापकम् इत संज्ञा प्रकृत्यर्थम् एतस्यात्। इत संज्ञा प्रकृत्यर्थ अर्थात इस संज्ञा विधानार्थम तत्र वर्तते। नहि अयम अनुबंधैः शल्यकवत शक्यः उपचेतुम् इत संज्ञायां हि दोषः स्यात् अयम हि द्वयोः इत संज्ञा स्यात् कयोः आद्यन्तयोः। तात्पर्यं किम् एतस्य? अर्थात नाना लिंग करणं यद् ज्ञापकं वर्तते भवतः यत् कथनं तद् उचितं नास्ति। इत संज्ञा प्रकृत्यर्थम इत संज्ञायाः प्रवृत्तये एतद् वर्तते। नहि अयम अनुबंधैः शल्यकवत शक्यः उपचेतुम्। यथा शल्यक इति प्राणी भवति, यत्र अनेके कंटकाः भवन्ति तस्य शरीरे, तो कंटक तुल्य पक्षैः व्याप्यते। नैवं सर्वानुबन्धयुक्तः अकारः शक्यः निर्देष्टुम्। तत्र अकारस्य भवान् यथा कथयति एकम एव अयं सर्वगुणम् उच्चारयेत् यत् कथनम् अस्ति तत् समीचीनं नास्ति। यतो यः शल्यक पक्षी तत्र प्राणिनि तत्र अनेके कंटकाः वर्तन्ते, तो कंटक तुल्यैः पक्षैः सह प्राणी व्याप्यते। तेन रूपेण सर्वानुबन्धः अकारः तत्र निर्देष्टुं न शक्यः। कथम्? आद्यन्तयोः एव इति संज्ञा विधानात् मध्यपातीनां श्रवण प्रसंगात्। यथा आद्यन्तयोः एव इति संज्ञा विधानात्, आद्यन्तयोः संज्ञा विधानात् मध्यपातीनां ग्रहण प्रसंगे स्यात् मध्यपातीनामपि ग्रहणं स्यात्। इति संज्ञैव आयच्छते व्याप्रियते इत्येव रूपेण आयम हि द्वयोः इति संज्ञा स्यात्। आयम इत्यस्य किं तात्पर्यम्? आयम अर्थात इस संज्ञैव आयच्छते व्याप्रियते इति आयम इत्यस्य तात्पर्य। आयम ही द्वयोः संज्ञा केवलं तत्र तस्य आद्यन्तयोः ग्रहणाय एवं तत्र इति संज्ञा स्यात्। तो केवलम् इति संज्ञायाः अर्थात् सर्वत्र प्रयोजनं भवति, निष्प्रयोजनम् इति संज्ञायाः विधानं कदाचिदपि न भवितुमर्हति इति तात्पर्यं वर्तते। तो इति संज्ञायां हि दोषः स्यात्। यतो हि सर्वत्र इति संज्ञा स्यात् तर्हि इति संज्ञायां द्वयोः इति संज्ञा स्यात्। तत्र द्वयोः आद्यन्तयोः आम्यं हि द्वयोः इति संज्ञा स्यात्। द्वयोः अर्थात् केवलं द्वयोः इति संज्ञा भवति। आदे इति संज्ञा भवति, अन्त्यस्य इति संज्ञा भवति। अन्त्यस्य इति संज्ञा विधायकं सूत्रं वर्तते हलन्त्यम् इति सूत्रम्। प्रत्ययस्य आदिभूतस्य संज्ञा विधायकं वर्तते तत्र चुटु इति सूत्रं वर्तते। एवमेव तत्र किं नाम तत्र सूत्रं यः तत्र लशक्व तद्धिते इति सूत्रं वर्तते, शः प्रत्ययस्य इति सूत्रं वर्तते। तो एतानि सर्वाणि सूत्राणि तत्र आदिभूतस्य इति संज्ञां विदधति। हलन्त्यमिति सूत्रं तत्र अन्त्यस्य इति संज्ञां विदधाति। अतः आयम हि द्वयोः इति संज्ञा स्यात्, केवलं द्वयोः एव भवति। यतो हि चेत् बहवः अनुबन्धाः स्युः तर्हि सर्वेषाम् इति संज्ञैव न स्यात्। तर्हि
सर्वगुण उच्चारणं कथं भवितुमर्हेत्? यः आदि स्यात् तस्य इति संज्ञा स्यात्, यः अन्त्यः स्यात् तस्य इति संज्ञा स्यात्। आदिश्चेत् तर्हि लशको तदेति इति सूत्रेण स्यात्। यथा क इत्यस्य भवति तत्रापि तद्धित् प्रत्यय भूतस्य न स्यात्। एवमेव तत्र यः अन्त्यः स्यात् तस्य हलन्त्यम् इति सूत्रेण स्यात्। तो इति संज्ञा न स्यात्। अतएव अत्र इति संज्ञायां ही दोषः स्यात् इति तात्पर्यम्। अर्थात इति संज्ञा न स्यात् तत्र अनुबंध विधाने भी तत्र अनुबंधत्वमेव तत्र नश्येत्। आयं हि द्वयोः इति संज्ञा स्यात्। अर्थात तत्र इति संज्ञा केवलम् आदेः स्यात्, अन्त्यस्य स्यात्, अन्यस्य न भवितुमर्हति। तो एवं तर्हि विषयेण तु पुनर्लिंगकरणात् सिद्धम्। तो तत्र विषयेण तु नानालिंगकरणात् सिद्धम् इत्यस्य विषये विषयेण तु पुनर्लिंगकरणात् सिद्धम् इति तत्र वार्तिकस्य स्वरूपं भवति। यदयं विषये विषये पुनर्लिंगम् अकारं करोति प्राग्दिव्यतो अण् शिवादिभ्यो अण् इति तेन ज्ञायते न अनुबंध संकरोऽस्ति यदि स्यात् पुनर्लिंगकरणम् अनर्थकं स्यात्। तात्पर्यं किम्? एकः एव अकारः भिन्न भिन्न स्थले एकेनैव अनुबंधेन आबध्यते। यथा प्राग्दिव्यतो अण् इत्यत्रापि अण् प्रत्ययः वर्तते, णकारानुबंधो वर्तते अकारे। पुनः एव स एव णकारानुबंधः शिवादिभ्यो अण् इति वर्तते। चेत णित्कृतं कार्यं सर्वत्र प्राप्नुयात् तर्हि एके एकत्र निर्दिष्टः अण् प्रत्ययः अन्यत्रापि तत्र णित् कार्यम् अकारत्वेन कर्तुं शक्नुयात्, किन्तु तन्न भवति। कथं? पुनर्लिंगकरणात्। प्राग्दिव्यतो अण् इत्यत्रापि णकारः अनुबन्धः कृतः, शिवादिभ्यो अण् इत्यत्रापि णकारः अनुबन्धः कृतः। तो तेन ज्ञायते न अनुबंध संकरोऽस्ति, अनुबंध संकरः न भवितुमर्हति यदि स्यात् पुनर्लिंगकरणम् अनर्थकं स्यात्। पुनः पुनः यत् अत्र अनुबंधकरणं वर्तते तन् अनर्थकं स्यात् इति समाधानं तत्र भाष्यकारः दत्तवान्। पुनः भाष्यकारः कथयति एवं नास्ति, यत् पुनः यत् पूर्वं यत् कथनं वर्तते तदपि समीचीनम्। अर्थात् विषयेण तु नानालिंगकरणात् इति यत् कथनं वर्तते वार्तिककारस्य तदपि कथनम् अलीकं नास्ति, व्यर्थं नास्ति। विषयेण अथवा पुनरस्तु विषयेण तु नानालिंगकरणात् सिद्धमित्येव ननु चोक्तम् इति संज्ञा प्रकृत्यर्थम् एतस्यात्। इति संज्ञा प्रकृत्यर्थम् एतस्यात् अर्थात् इति संज्ञा तत्र न भवितुमर्हेत्। अतः भिन्नं भिन्नं लिंगकरणं तत्र पृथक् पृथक् कृतं वर्तते। ननु चोक्तम् इति संज्ञा प्रकृत्यर्थम् एतस्यात् इति नैष दोषः। लोकतः एतत्सिद्धम्। लोकतः तत्र सिद्धं भवति। कथं लोके सिद्धं भवति? तद्यथा लोके कश्चित् एवं देवदत्तम् आह, इह मुण्डो भव, इह जटिलो भव, इह शिखी भव इति यल्लिङ्गः यत् रुच्यते तल्लिङ्गस्तत्रोपतिष्ठते। एतस्य किं तात्पर्यम्? अर्थात् सर्वाणि लिंगानि एकस्मिन् युगपदेव सर्वत्र नारोप्यन्ते। पृथक् पृथक् देशे समये च तेषां तल्लिंगं तिष्ठति। लोके यथा देवदत्तं कति इह मुण्डो भव, तो तस्मिन् समये तद्देशे सः मुण्डः भवति। इह जटिलो भव अर्थात् कस्मिन् कार्यविशेषे जटिलस्य देवदत्तस्य आवश्यकता भवति, तत्र देवदत्तः जटिलः भवति। इह शिखी भव, कुत्रापि तत्र शिखाधारणत्वेन तस्य उपस्थितिः आवश्यकी भवति इति कृत्वा तत्र सः शिखी भवति। तो एवं यस्मिन् देशविशेषे तत्र मुण्डस्य देवदत्तस्य आवश्यकता तत्र मुण्डः भवति, यत्र जटिलस्य देवदत्तस्य आवश्यकता तत्र जटिलः भवति, यत्र शिखिनः देवदत्तस्य आवश्यकता तत्र शिखी भवति। एवं यत्र ककारः यत्र अकारः कित् आवश्यकः तत्र कित् क्रियते, यत्र णकार तत्र णित् आवश्यकः तत्र णित् क्रियते, यत्र तत्र ईत् आवश्यकः तत्र ईङ् यथा ऐ इति प्रत्ययः भवति, अण् प्रत्ययः भवति, अक् प्रत्ययः भवति अथवा क प्रत्ययः भवति। तो एवं
यस्य आकारस्य यस्मिन् समये यः अनुबन्धः कार्यविधान आवश्यकः भवति तेन अनुबन्धेन अनुबद्धः सः अकारः भवति। अतः लोके लोकादेव ज्ञायते यत्र नानालिङ्गकरणात् सिद्धं विषेण तु नानालिङ्गकरणात् सिद्धं भवति यत् अनुबन्ध संकरः न भवति। अतएव अत्र एवं अयम् आकारः यल्लिङ्गः यत्र उच्यते तल्लिङ्गः तत्र उपस्थाप्यते। यल्लिङ्गः अर्थात् यद अनुबन्धकः यद अनुबन्ध विशिष्टः यत्र उपदिश्यते तदनुबन्ध विशिष्टः एव तत्र गृह्यते, अन्यत्र तु स न गृह्यते इत्यर्थः। यथा जटिलस्य देवदत्तस्य यत्र आवश्यकता भवति, यत्र जटिलस्य देवदत्तस्य आवश्यकता भवति तत्र जटिलः देवदत्तः उपतिष्ठति। यत्र च तत्र मुण्डस्य देवदत्तस्य आवश्यकता भवति तत्र मुण्डः देवदत्तः उपतिष्ठते। यत्र च शिखिनः देवदत्तस्य आवश्यकता भवति तत्र शिखी देवदत्तः उपतिष्ठते। एवं रूपेणैव सर्वत्र तथा व्यवहारः भवति। यत्र कुत्रापि तत्र तेन रूपेण तस्य उपस्थितिः जायते। एवं अयम् अकारः यल्लिङ्गः यत्र उच्यते तत्र तल्लिङ्गः उपस्थाप्यते। अनेन स्पष्टं भवति। अधुना तत्र पुनरपि विचार्यते यत यदुच्यते एकाजनेकाज ग्रहणोश्चानुपत्तिः इति। तो यद अत्र यतोहि एकः एव इकारः किरि इत्यत्र वर्तते, गिरि इत्यत्र वर्तते, एकः एव अकारः घटः इत्यत्र वर्तते, तेन घट इत्यत्र द्वज लक्षण अत्र ष्ठन् प्रत्ययस्य प्राप्तिः न स्यात् न द्वचष्ठन् इति सूत्रेण। एवं किरिणा गिरिणा इत्यत्र सावेकाचस् तृतीयादिर्विभक्तिः इति सूत्रेण अत्र एकाच्त्वमादाय अत्र उदात्तत्वं स्यात् विभक्तेः इत्यपि यः दोषः उपस्थापितः सोऽपि दोषः अत्र न भवति। कथम्? एकाजनेकाज ग्रहणश्चानुपत्तिः इति एकाजनेकाज ग्रहणश्चावृत्ति संख्यानात् अत्र आवृत्ति संख्यानात् दोषाभावः, अर्थात एकस्यैव वस्तुनः आवृत्ति भवितुमर्हति। एकाज अनेकाज ग्रहणश्चावृत्ते संख्यानात् अनेकास्त्वं भविष्यति। तो एकाज अनेकाज ग्रहणसु च आवृत्ते संख्यानात् तस्य आवृत्तिः क्रियते। तो आवृत्त्याः तस्य दोषस्य तत्र समाधानं भवितुमर्हति। यथा तत्र वेद विषये विचारः भवति, तत्र सप्तदश सामिध्येन्यो भवन्ति इति त्रिः प्रथमान्वाः त्रिरुत्तमाम् इति आवृत्तितः सप्तदशत्वं भवति। अयं विषयः तत्र श्रौतसूत्रे समागतः। तत्र प्रकृतियागः विकृतियागः भवति। तो विकृतियागे त्रयोदश सामिध्येन्याः गृहीताः भवन्ति, किन्तु तत्र सप्तदश सामिध्येनीनाम् आवश्यकता भवति इति कृत्वा प्रथमा या सामिध्येनी सा त्रिधा आवृत्यते। एवं या त्रयोदशा सामिध्येनी सापि त्रिधा आवृत्यते। तो आहत्य तत्र सप्तदश सामिध्येन्यः भवन्ति। यद्यपि प्रथमा एका एव वर्तते, त्रयोदशा अपि एकैव वर्तते, किन्तु बारं तां सामधेनीम् आदायैव वारत्रयं तत्कार्यं क्रियते। प्रथमया सामधेन्या सप्तदशया सामधेन्या च तेन आहत्य तासां गणना या क्रियते सा सप्तदश भवति। एवमेव सप्तदश सामधेन्याः भवन्ति इति तस्य तात्पर्यं। तिः प्रथमाम् अन्वाः त्रिः उत्तमाम्। उत्तम इति शब्दः अन्त्यस्य पर्यायः, उत्तमाम् अन्तिमाम् इत्यर्थः। तो एवं रूपेण आवृत्तितः सप्तदश संख्या भवति सामधेनीनां।
तथैव अत्रापि यद्यपि इकारः एकः वर्तते किन्तु इकारस्य तत्र आवृत्तिः क्रियते। की घटकः इकारः, पुनः रि घटकः इकारः, गि घटकः इकारः, रि घटकः इकारः। तत्र किरणा गिरणा इत्यत्र एकस्यैव इकारसत्वापि सत्वादपि आवृत्त्या तत्र द्वित्वं सिद्ध्यति, अर्थात् द्व्यच्त्वम् आगच्छति। किरि इत्यत्रापि गिरि इत्यत्रापि, तेन अत्र एकाच्त्वं न भवति। एकाच्त्वाभावात् किरणा गिरणा इत्यत्र याट्टा विभक्ति, तस्याः विभक्ते अत्र सावेकाचस् तृतीयादि विभक्ति सूत्रेण उदात्तत्वं न सिद्ध्यति द्व्यच्त्वात्। एवमेव घट इत्यत्र यद्यपि एकः एव अकारः तथापि घ घटकः ट घटकः आवृत्त्या तत्र द्विधा तिष्ठति। अस्माद्धेतुः द्व्यच्तात् न द्व्यचष्ठन् इति सूत्रेण अत्र ठन् इति प्रत्यये कृते सति एतस्य स्वरूपं सिद्ध्यति। तेन घटेन तरति घटिकः इति रूपं निष्पद्यते। तो इत्थम् अत्र आवृत्तितः अनेकाच्त्वम् आदाय घटेन तरति घटिकः असावेकाचस् तृतीयादि विभक्ति इति सूत्रस्य तत्र प्रवृत्त्यभावात् अनुदात्तौ सुपितौ सूत्रेण न घटकस्य आकारस्य तत्र अनुदात्तत्वं सिद्ध्यति, उदात्तत्वं न सिद्ध्यति। अत्र पुनः अपि एकः प्रश्नः भवति, भवेद् आवृत्तितः कार्यं परिहृतम् इह तु किरणा गिरणा इति एकाज लक्षणम् अन्तोदात्तत्वं प्राप्नोत्येव। अर्थात आवृत्तितः कार्यं तत्र भवितुम् अर्हति, किन्तु किरणा गिरणा इत्यत्र तु एकः एव इकारः वर्तते। आवृत्तौ सत्यामपि तत्र एकः एव स्यात्, तो कथम् अत्र भवितुम् अर्हति तथा। अतः अत्र सावेकाचस् तृतीयादि विभक्ति सूत्रेण अत्र तु उदात्तत्वं स्यादेव विभक्तेः इति प्रश्नः, आक्षेपः पुनरपि भवति भाष्यकार माध्यमेन। भवेत् आवृत्तितः कार्यं परिहृतम् इह तु खलु किरणा गिरणा इति एकाज लक्षणम् अन्तोदात्तत्वं प्राप्नोत्येव इति कथनम् आगतम्। तदा उच्यते एतदपि सिद्धम्, अर्थात् एतदपि सिद्धं भवति। कथं सिद्धं भवति? लोकतः एव सिद्धं भवति। तद्यथा ऋषि सहस्रम एकाम कपिलाम एकैकशः सहस्र कृत्वा दत्वा तया सर्वे ते सहस्र दक्षिणाः संपन्नाः एवं इहापि ए अनेकास्त्वं भविष्यति। तात्पर्यम् इत्थम् अस्ति, यत्र अनेके विषयाः, यत्र अनेके तत्र सन्ति पदार्थाः, तत्र भवतु नाम एकस्य पदार्थस्य आवृत्तिः अपरस्य पदार्थस्य आवृत्तिः, किन्तु यत्र एकः एव पदार्थः वर्तते तत्र आवृत्त्यापि कथं तत्र द्वित्वं बहुत्वं वा सिद्ध्येत्, तत्र एकत्वस्य हानि तु न भवितुमर्हति। अतएव याः सप्तदश सामिधेन्याः सन्ति, तो प्रथमायाः सामिधेन्याः त्रयोदशायाः सामिधेन्याः आवृत्तौ सत्यां तत्र सप्तदशत्वं सिद्ध्यति भवतु न, तत्र तु भिन्ना एव स्थितिः वर्तते। किन्तु किरणा गिरणा इत्यत्र तु इकारः एकः एव, एकारस्य आवृत्तौ सत्यामपि तस्य एकत्वस्य हानि न भवितुमर्हति। तत्र एकत्वस्य व्यवहारः स्यात्, कथं द्वित्वस्य व्यवहारः भवितुमर्हति। अतः एकाच्त्वम् आदाय किरणा गिरणा इत्यत्र विभक्तेः उदात्तत्वं स्यादेव सावेकाचस् तृतीयादि विभक्ति इति सूत्रेण। यदि प्रश्नः तत्र असमाहितः एव तिष्ठति, एतस्मिन् विषये भाष्यकारः तत्र वैदिकोदाहरणेन तत्र तस्य समाधानं विधाति। लोकतः तद् यथा तत्र एका एव गौः आसीत्, किन्तु तस्मिन् यागविषये सहस्रगोदानस्य संकल्पः कृतः, तर्हि एकस्यां गवि सत्यां सहस्रगोदानस्य स्वरूपस्य स्थितिः कथं भवितुमर्हेत् इति प्रश्नः। तत्र ऋषयः, तत्र एकः यः प्रधानः ऋषिः भवति, स अन्यस्मै ऋषये तां गां ददाति, अन्यश्च ऋषिः तां गां तत्र क्रीणाति द्रव्यैः। तो द्रव्येण क्रयणेन
सा गौः तस्य ऋषेः भवति, सा च अन्यस्मै ददाति। एवं वारं वारं गवेः तत्र गोः दानम् अथ च क्रयणं भवति स्म। तेन सहस्रवारं दानस्य सहस्रवारं क्रयणस्य सत्वात् ते सर्वेपि तत्र सहस्रसंख्याकानां गवां दानस्य पुण्यम् अलभन्त इति तत्र ज्ञायते। ऋषिसहस्रम् एकं कपिलाम् एकैकशः सहस्र कृत्वा, एकैकशः अर्थात् वारं वारं सहस्र कृत्वा नाम तत्र क्रयणं विधाय सहस्र कृत्वा सहस्रं तत्र आयत्तीकृत्य क्रयद्वारा स्वकीयं स्वामित्वं तत्र स्थापयित्वा पुनः अन्यस्मै दत्तवन्तः। तो सहस्र कृत्वा दत्त्वा तया सर्वे तया एकैनैव गवा सर्वे ते सहस्रदक्षिणाः सम्पन्नाः, सहस्रगोदायकाः सम्पन्नाः। तो यदा एकस्याः तत्र गवेः पृथक् पृथक् क्रयणेन स्वायत्तीकृत्य यदा तत्र सहस्रदक्षिणत्वं भवितुमर्हति तर्हि एकम् एव इकारम् आदाय आवृत्तितः तत्र द्व्यच्तं भवितुमर्हति न वा इति विचारणीयः प्रश्नः। यदा सहस्रदक्षिणात्वं भवितुमर्हति तदा एतस्य द्व्यस्तमपि भवितुमर्हति। फलतः अत्र किरि इत्यत्र गिरि इत्यत्र द्व्यस्तं सिद्ध्यति, एकास्त्वं नास्ति। तस्मात् गिरिशब्दात् किरिशब्दात् विहिता या टा विभक्ति, तो या विहिता टा विभक्ति वर्तते तत्र सावेकास्य तृतीयादि विभक्ति सूत्रेण अत्र उदात्तत्वं न भवति, अतः कश्चन दोषः नास्ति। एवं दोषस्य परिहारम् अत्र जायते। अत्र ऋषिसहस्रं वर्तते। ऋषिसहस्रम् इत्यस्य किं स्वरूपम् अर्थात् कथम् एतस्य सिद्धिः भवितुमर्हति। तो अत्र सहस्रं ऋषयः इति ऋषिसहस्रम्, अत्र कर्मधारय समासः। तत्र भाष्य प्रामाण्यादेव अत्र ऋषिशब्दस्य पूर्वनिपातः वर्तते, ऋषिशास्त्रम् इति शब्दः निष्पद्यते। तो ऋषिशास्त्रम् एकां कपिलाम् एकैकशः सहस्र कृत्वा ते सहस्रदक्षिणाः सम्पन्नाः। तो एवं रूपेण आवृत्तितः अपि लोकप्रमाणादेव इत्थं सिद्ध्यति यत्र तत्र द्व्यस्तं त्र्यस्तं वा भवितुमर्हति। तत्र यतो हि समयः सञ्जातः अतः अद्यैव अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्। अपि च एकं सूचनीयं, तत्र श्वः स्वतन्त्रता दिवसः, अनन्तरं तत्र परश्वः अष्टमी तिथि, अतः दिनद्वयस्य अवकाशः भविता। सर्वेभ्यो नमः।